नमो नमः मित्राणि। पूर्वं वयं बालतोषिणी पुस्तिकायाः प्रथमपाठस्य अष्टम अंशपर्यन्तम् अध्ययनं कृतवन्तः। अधुना अस्मिन् वीडियो मध्ये प्रथमपाठस्य नवम अंशतः एकादश अंशपर्यन्तम् अभ्यासं करिष्यामः। सूचना अस्ति, एतत् चित्रं पश्यतु, 10 बन्धुवाचकयुक्तानि वाक्यानि लिखतु। उदाहरणमस्ति दशरथस्य पत्नी कौसल्या। द्वितीयमुदाहरणं कौसल्यायाः पतिः दशरथः। तदनुसारं वयं वाक्यानि प्रथमं जनकस्य पत्नी सुनयना। सुनयनायाः पतिः जनकः। रामस्य पत्नी सीता। रामस्य पत्नी सीता। सीतायाः पतिः रामः। सीतायाः पतिः रामः। दशरथस्य पत्नी सुमित्रा। दशरथस्य पत्नी सुमित्रा। सुमित्रायाः पतिः दशरथः। सुमित्रायाः पतिः दशरथः। रामस्य माता कौसल्या। रामस्य माता कौसल्या। कौसल्यायाः पुत्रः रामः। कौसल्यायाः पुत्रः रामः। लक्ष्मणस्य पत्नी उर्मिला। लक्ष्मणस्य पत्नी उर्मिला। उर्मिलायाः पतिः लक्ष्मणः। उर्मिलायाः पतिः लक्ष्मणः। षष्ठं वाक्यं भविष्यति रामस्य पुत्रः लवः। रामस्य पुत्रः लवः। लवस्य पिता रामः। सप्तमं वाक्यं रामस्य पुत्रः कुशः। कुशस्य पिता रामः। लवस्य माता सीता। लवस्य माता सीता। सीतायाः पुत्रः लवः। सीतायाः पुत्रः लवः। कुशस्य माता सीता। कुशस्य माता सीता। सीतायाः पुत्रः कुशः। सीतायाः पुत्रः कुशः। जनकस्य पुत्री सीता। जनकस्य पुत्री सीता। सीतायाः पिता जनकः। सीतायाः पिता जनकः। लक्ष्मणस्य माता सुमित्रा। लक्ष्मणस्य माता सुमित्रा। सुमित्रायाः पुत्रः लक्ष्मणः। सुमित्रायाः पुत्रः लक्ष्मणः। प्रथमपाठस्य दशमंशमस्ति महाभारते एकैकस्य कृते एतेषां बन्धुत्वं कथमस्ति। पंच वाक्यानि लिखतु। એટલે કે મહાભારતમાં નીચે આપણને શબ્દો આપેલા છે, એના માટે બંધુત્વમ એટલે કે સંબંધવાચક શબ્દો એનો ઉપયોગ કરીને આપણે વાક્યો બનાવવાના છે. તો આ રીતે વાક્ય બનશે. ઉદાહરણ આપેલું છે, કૃષ્ણઃ વસુદેવસ્ય પુત્રઃ. એ જ રીતે આપણે બીજા સંબંધવાચક શબ્દોનો ઉપયોગ કરીને વાક્યો બનાવીશું. જેમ કે કૃષ્ણઃ સુભદ્રાયાઃ ભ્રાતા. કૃષ્ણઃ દેવક્યાઃ પુત્રઃ. કૃષ્ણઃ અર્જુનસ્ય સખા. કૃષ્ણઃ અર્જુનસ્ય સારથિ. कृष्णः सत्यभामायाः पतिः. सुभद्रा, तो सुभद्रा अर्जुनस्य पत्नी. सुभद्रा कृष्णस्य भगिनी. सुभद्रा बलरामस्य भगिनी. सुभद्रा अभिमन्युः माता. सुभद्रा कुन्तायाः पुत्रवधू. अधुना महाभारते कर्णस्य कृते एतेषां बन्धुत्वं कथमस्ति। कर्णः परशुरामस्य शिष्यः।
कर्णः दुर्योधनस्य मित्रः, कर्णः अंगदेशस्य अधिपतिः, कर्णः अतिरथस्य पालकपुत्रः, कर्णः सूर्यस्य पुत्रः। द्रौपदी, द्रौपदी द्रुपदस्य पुत्री, द्रौपदी धृष्टद्युम्नस्य भगिनी, द्रौपदी अर्जुनस्य पत्नी, द्रौपदी युधिष्ठिरस्य पत्नी, द्रौपदी कुन्तायाः पुत्रवधू। अधुना प्रथमपाठस्य 11 अंशमस्ति। उदाहरणं पश्यतु, वाक्यं लिखतु। शिवः भक्तः, नामः मार्कण्डेयः इत्येतानि शब्दानि सन्ति। उदाहरणमस्ति, शिवस्य भक्तस्य नाम मार्कण्डेयः। तदनुसारं रामः आयुधं नाम कोदण्डः। वाक्यं भविष्यति, रामस्य आयुधस्य नाम कोदण्डः। व्यासः पुस्तकं नाम महाभारतम्। व्यासस्य पुस्तकस्य नाम महाभारतम्। सीता जननी नाम सुनयना। सीतायाः जनन्याः नाम सुनयना। पार्वती पुत्रः नाम विनायकः। पार्वत्याः पुत्रस्य नाम विनायकः। मेघदूतं लेखकः नाम कालिदासः। मेघदूतस्य लेखकस्य नाम कालिदासः। अत्र एकं सुभाषितमस्ति, हस्तस्य भूषणं दानं, सत्यं कंठस्य भूषणं, श्रोत्रस्य भूषणं शास्त्रं, भूषणैः किं प्रयोजनम्। धन्यवादः मित्राणि। यदि अयं पाठः उपयोगी अभवत् तर्हि कृपया चैनलं सब्स्क्राइब करोतु तथा अभिप्रायं कमेंट द्वारा निवेदयतु। पुनरपि शिक्षायाः यात्रायां मिलामः। शुभं भवतु। नमो नमः।